ओम सर्वेषां मंगलं भूयात् सर्वेषां निरामया उलुत्तनी दिबेन ना सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् बन्धन्तु सर्वभूतानि निराकाङ्क्षानि सन्तु च प्रीतिरस्तु परस्परं मयेहि ओम सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनाधीतमस्तु मा विद्विषावहै ओम अजोष्य अजमहि देहि बीर्जमसि बीर्जमयि देहि सहमसि सहमयि देहि बलमसि बलमयि देहि पुराक्रमसि पुराक्रमयि देहि तेजमसि तेजमयि देहि ओम शांति अंतरिक्ष शांति पृथ्वी शांति आप शांति औषध